ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र त्रयोविंशतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः मघवा बहुलम् इति सूत्रं पठितं। तत्र औणादिकः नकारान्तः मघवन् इति शब्दः कश्चन सिद्ध्यति। श्वन् नुक्षन् पूषन् प्लीहन् इत्यादि सूत्रेण तस्य नकारस्य स्थाने विकल्पेन त्रादेशः भवति, अर्थात् तृ इति आदेशः भवति। अतः त्रादेशः अयं यः तस्य विकल्पप्रवृत्त्या रूपभेदः कश्चन भवति। तत्र मघवन् शब्दस्य वा तृ इति अन्तादेशः स्यात् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र तस्य ऋ वर्णः इति संज्ञकः भवति, त इत्येव तस्य अवशिष्यते, मघवत् इति रूपम् अस्माकं सविधे लभ्यते। ततः लक्ष्यं मघवान् इति। तत्र नकारस्य श्रवणं यथा स्यात् पदस्य अन्ते, तदर्थं तत्र नुं विधानम् आरब्धम्। अस्माभिः सूत्रं पठितम्, उगितजां सर्वनामस्थाने धातोः इति। अत्र अर्थः दृष्टः, अधातोः उगितः न लोपिनः अञ्चतेश्च नुमागमः स्यात् सर्वनामस्थाने परे इति। ततः सर्वनामस्थानसंज्ञके परतः तद् हल्ङ्यादिना सोर्लोपः, संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः, उपधादीर्घः नाम सर्वनामस्थाने च सम्बुद्धौ इत्यनेन उपधायाः दीर्घः च कृतः। मघवान् इति रूपं तत्र साधितम्। ततः तत्र उक्तं यत् दीर्घे कर्तव्ये, नाम पूर्वपक्षः, दीर्घे कर्तव्ये संयोगान्तलोपस्य असिद्धत्वात् नान्तत्वाभावात् यथा पञ्चन् इति शब्दे दीर्घः न सम्भवति, तद्वत् प्रकृते अपि दीर्घः न स्यात् संयोगान्तलोपस्य असिद्धत्वात्। परन्तु तत्रोक्तं नाम मूले इह दीर्घे कर्तव्ये संयोगान्तलोपस्य असिद्धत्वं न भवति। कुतः? बहुलग्रहणात्। बहुलग्रहणात् एतादृशी अनुकूला व्यवस्था कल्पयितुं शक्यते इति भावः। नाम मघवान् इति उपधादीर्घयुक्तं रूपं सिद्ध्यति इति, अन्यथा मघवन् इत्येव स्यात्
प्रथमाविभक्तेः एकवचने अपि। तत्र बहुलग्रहणस्य स्वरूपम् अस्माभिः व्याख्यायां पठितं। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद्विभाषा, क्वचिदन्यदेव शिष्टप्रयोगाननुसृत्य लोके विज्ञेयमेतद्बहुलग्रहेतु इति। अतः प्रकृते मघवान् इति रूपम् उपधः दीर्घे सति सिद्ध्यति, नाम संयोगान्तलोपस्य प्रकृतिसिद्धत्वमेव भवति बहुलग्रहणसामर्थ्यात् इति। ततः भाष्ये मघवा बहुलमिति सूत्रं प्रत्याख्यातं वर्तते। भाष्ये व्याख्यायां भाष्यस्य स्वारस्यम् आदाय कैयटेन इति मूले ग्रन्थकारेण उक्तं। तत्र उक्तं तथा च श्वन्नुक्षन् इति निपातनात् मघशब्दान् मतुपा च भाषायामपि शब्दद्वयम् आश्रित्य एतत् सूत्रं प्रत्याख्यातम् आकरे इति। एवं खलु श्वन्नुक्षन् इति निपातनात् तत्र श्वन्नुक्षन् इति निपातनात् मघशब्दात् मतुपा च, नाम श्वन्नुक्षन् इत्यत्र मघवन् शब्दः निपात्यते। एवं खलु मघशब्दात् मतुपा च भाषायामपि शब्दद्वयसिद्धं, नाम भाषायां नाम लोके अपि इदं शब्दद्वयं सिद्धं भवति इति आश्रित्य शब्दद्वयसिद्धिमाश्रित्य एतत् सूत्रं नाम मघवा बहुलम् इति सूत्रम् आकरे प्रत्याख्यातं वर्तते इति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। तथा चेत् इत्यतः पुनः पश्यामः। त्रादेशपक्षे व्याख्यायां त्रादेशपक्षे संयोगान्तलोपस्य असिद्धत्वाभावम् अभ्युपगम्य एव इत्यर्थः। निपातनादिति न कनिन् प्रत्ययस्य अवुगागमस्य घत्वस्य इति त्रयाणां निपातनात् इत्यर्थः। तथा च नान्तः मघवन् शब्दः सिद्ध्यति इति भावः। मघशब्दादिति धनपर्यायादिति इत्यर्थः। मघः धनम् अस्य अस्ति इत्यर्थे मतुपि मादुपधः याश्चति वद्वे तान्तः मघवच्छब्दः सिद्धः इति भावः। भाषायामपि इति लोके छन्दसि च इत्यर्थः। शब्दद्वयेति मघवन् शब्दः मघवच्छब्दः च इति शब्दद्वयं मघवा बहुलम् इत्यस्य फलम्। एवं खलु त्रादेशः कर्तव्यः यस्मिन् पक्षे तत्र तु मघवन् तत्र मघवत् इति शब्दः, तदभावपक्षे मघवन् इति शब्दः नैव, मघवन् इति नान्तं यद् वर्तते तत्र त्रादेशं कृत्वा मघवत् इति साधयामः विकल्पेन, नाम एकस्मिन् पक्षे मघवन् इति नान्तम्, एकस्मिन् पक्षे मघवत् इति तान्तम्। अथ औणादिकेन सूत्रेण तद्धितं मतुपा च एतद्रूपद्वयं मूलतः सिद्ध्यत्येव खलु। एवं खलु तत् सिद्धिमाश्रित्य नाम तस्य प्रकारान्तरेण सिद्धिः जायमाना एव भवति। तर्हि मघवा बहुलम् इति सूत्रं किमर्थं कर्तव्यम् अनपेक्षितम् इति आकरे तत्र उक्तम्। आकरे इति केशाद्वोऽन्यतरस्याम् इति सूत्रे कैयटग्रन्थः इत्यर्थः। एवं किल। तदेव आकरग्रन्थः नाम तदेव मूलग्रन्थः अथवा यत्र विस्तरेण चर्चा वर्तते। महाभाष्यम् इत्यपि भवति, तद् प्रसिद्धानि व्याख्यानानि अपि भवन्ति।
कैयटग्रन्थः इति कथयन् अस्ति। इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। अयञ्च हलन्तपुल्लिङ्गप्रकरणस्य 23तमः पाठः सम्पन्नः। अधुना तावत् अस्माकं क्रमे तत्र 24तमः पाठः प्रकरणस्य अस्य भवति आरब्धः। तत्र अग्रे पश्यन्तु किं कथयति। तत्र ह्येवम् उक्तं नाम केशादोऽन्यतरस्याम् इत्यत्र कैयटेन इत्थम् उक्तं। किमुक्तं? मघवा बहुलम् इत्येतन्न कर्तव्यम्। इदं सूत्रं न कर्तव्यम्। श्वन्नुक्षुन् इति निपातनात् मघशब्दात् मतुपाच भाषायामपि शब्दद्वयस्य सिद्धत्वात्। नाम लोके अपि वेदे अपि वा न वा सिद्ध्यति, शब्दद्वयमपि सिद्ध्यति। मघवान् इति मतुप्रत्ययान्तत्वेन सेत्स्यति खलु यथा बलवान् इत्यादीनि साधयामः। त्रादेशपक्षे सेत्स्यति। मघवन् इति त्रादेशाभावपक्षे अपि रूपं सेत्स्यति। मघवा इति तदग्रे वक्ष्यते अचिरेण इति कथयति। त्रादेशपक्षे संयोगान्तलोपस्य असिद्धत्वात् दीर्घाभावाश्रयणेन मघवन् इति रूपं मघवन् इति लप्स्यते। मतुपि तु अत्वसन्तस्य चाधातोः इति दीर्घे मघवान् इति रूपं रूपभेदापत्या तदसङ्गतिः स्पष्टा एव इति भावः। एवं खलु न त्रादेशपक्षे संयोगान्तलोपस्य असिद्धत्वविचारः अस्माभिः कृतः खलु। असिद्धत्वात् दीर्घाभावाश्रयणे नाम दीर्घः न भवति आश्रयेण मघवन् इति रूपं नाम मघवन् इति रूपं भवति। मतुपि तु नाम मतुपि यदा परतः भवति तदा तु अत्वसन्तस्य च धातोः अत्वन्तं वर्तते खलु इति दीर्घे नुमि च इत्यपि तत्र वक्तव्यं। नुमि मघवान् इति रूपम् इति रूपभेदापत्या नाम इति रूपभेदस्य आपत्या प्राप्त्या इति भावः। तदसङ्गतिः स्पष्टैव इति भावः। तद् असङ्गतिः नाम तस्य सूत्रस्य सङ्गतिः अथवा तस्य सूत्रस्य अपेक्षा। एवं खलु स्पष्टा एव इति कथयति। तस्य असङ्गतिः नाम अत्र किञ्चित् विमर्शः कर्तव्यः। तस्य असङ्गतिः नाम सूत्रस्य असङ्गतिः वा अथवा भाष्ये आकरग्रन्थे नाम कैयटग्रन्थे उक्तस्य सिद्धान्तस्य असङ्गतिः वा। यतो हि एषः किं कथयन् अस्ति, मघवन् मघवान् इत्येवं रीत्या रूपद्वयेन लप्स्यते। परन्तु अस्माभिः रूपं किं साधितं? त्रादेशपक्षे मघवान्, त्रादेशाभावपक्षे किं साधनीयमस्ति अग्रे? मघवा, मघवन् क्व साधनीयं वर्तते वा न वा। अतः अस्यां पङ्क्तौ तदसङ्गतिः स्पष्टा एव इति यत् कथयन् अस्ति, सूत्रस्य असङ्गतिः वा अथवा कैयटेन उक्तस्य सिद्धान्तस्य असङ्गतिः वा इति अग्रिमद्वित्राः पङ्क्तीः पठित्वा स्फुटीभविष्यति। पश्यन्तु किं कथयति अग्रे। वस्तुतस्तु कन्यन्तस्य नाम औणादिकः कन्यन्तः साधितः खलु प्रत्ययस्वरेण अन्तोदात्तत्वं। प्रत्ययस्वरेण अन्तोदात्तत्वं भवति। मतुपि तु ह्रस्वनुभ्यां मतुप् इति मतुप् उदात्तत्वस्य
मतुबुदात्तत्वस्य नाम मतुपः उदात्तत्वस्य न गोष्वन् इति प्रतिषेधे सति नाम इत्यादिना सूत्रेण प्रतिषेधे सति पित्वात् अनुदात्तत्वे मतुपित् भवति अनुदात्तौ सुप्पितौ इति उच्यते अस्माभिः अग्रे नियमः पठिष्यते स्वरविषये। पित्वात् अनुदात्तत्वे घकारात् अकारस्य मघवत् इत्यत्र घकारात् परतः यः अकारः वर्तते फिट् स्वरेण उदात्तत्वं फिट् सूत्राणि अपि कानिचन भवन्ति तानि अपि अग्रे पठिष्यन्ते। तेन उदात्तत्वम् इति फलभेदात् एवं रीत्या फलभेदः भवति। कनिन् प्रत्ययन्तत्वेन तत्र प्रत्ययस्वरेण अन्तोदात्तत्वं भवति। मतुपि तु तद् मतुप् उदात्तत्वस्य प्रतिषेधः आदौ भवति, तदनन्तरं पित्वात् अनुदात्तत्वं भवति। पित्वात् अनुदात्तत्वे सति घकारात् परतः यः अकारः तस्य फिट् स्वरेण उदात्तत्वं भवति। नाम एकत्र अन्तोदात्तत्वम् अपेक्षितम्, एकत्र मध्योदात्तत्वम् अपेक्षितम् इति भावः। कथयति इति फलभेदात् नाम एवं रीत्या फलभेदः वर्तते। नाम स्वरे विशेषः तत्र अपेक्षितः वर्तते। कैयटग्रन्थः चिन्त्यः एव। कैयटेन यद् वैयर्थ्यम् उक्तं तत्तु चिन्तनीयमेव। इति व्याख्यातुः मतम्। अयं विचारः उद्ग्रन्थे अपि क्वचित् स्यात्, नाम शब्देन्दुशेखरादिष्वपि स्यात् एव। अतः कैयटेन यद् वैयर्थ्यमुक्तं तत्तु नितान्तं चिन्तनीयमेव। यतोहि तथा नाम तत्र अस्माकं मघवा बहुलमिति त्रादेशपक्षे अपेक्षितस्वरप्राप्तिः भवति। यच्च सूत्राभावे न भवति इति वक्तुम् अत्र इष्टं वर्तते इति मम भाति। यतः कैयटग्रन्थः चिन्त्यः इति उक्तं खलु। कैयटेन यदुक्तं तत् चिन्तनीयम् इति। यदि कैयटस्य वचनं सम्यक् स्यात् तर्हि सः चिन्त्यः इति कुतः उच्यते? अत्र स्वरे एव तत्र फलभेदः भवति इति। अतः सूत्रं विहाय प्रकारान्तरेण एव सिद्धिः भवति इति तु तत्र इतोपि अत्र विमर्शः कर्तव्यः स्यात् किल। भाष्यव्याख्यायां कैयटस्य इदं मतं भवति, भाष्यकारस्य तु नास्ति इत्यपि अस्ति। कैयटग्रन्थः अपि आकरशब्देन व्यवह्रियते। इति कश्चन अत्र विशेषः उक्तः वर्तते। अत्र तदेव इतोपि अधिका स्पष्टता तु स्वरज्ञानात् परं भवति। स्वरविषये च अस्माभिः अग्रे बहु किमपि पठनीयं वर्तते। स्वरप्रकरणमेव एकं पृथक्तया वर्तते, महत्प्रकरणं, यच्च कौमुद्यां पृथक्तया कृतं वर्तते। वैदिकी प्रक्रिया स्वरप्रकरणञ्च। अस्तु, भवतु। नाम प्रकारान्तरेणापि एतत् सूत्रं नाम एतद्रूपद्वयं साधयितुं शक्यते इति कैयटस्य मतम् एवं भवति इति एतावद्वा सद्यः अस्माभिः बुद्धौ स्थापनीयमेव। ततः अग्रे कथयति व्याख्याता। मघवान् इति दीर्घः शिष्टसम्मतः च
इत्याह नाम शिष्टसम्मतः वर्तते मघवान् इति शिष्टैः। अत्र उपधायाः दीर्घः प्रयुक्तः दृश्यते। आह किमाह हविरिति मूले पश्यन्तु। हविर्जक्षिति निश्शङ्को मखेषु मघवानसौ इति भट्टिः कविः भट्टिः प्रयुङ्क्ते। भट्टिकाव्यं प्रसिद्धं वर्तते काव्यलोके व्याकरणलोके च। एवं खलु तत्र मघवान् इति प्रयुक्तं वर्तते। व्याख्याता कथयति मखेषु यज्ञेषु निश्शङ्कः असौ मघवान् हविर्जक्षिति। जक्षिति अर्थात् भक्षयति इत्यर्थः। तर्हि मघवान् इति वर्तते नाम यज्ञप्रसङ्गः। तत्र मघवच्छब्दः देवताविशेषाय उक्तः स्यात्, तस्मै दीयमानः हविः पदार्थः तेन भक्ष्यते इति भावः। तत्र मघवान् इति प्रयुक्तं समीचीनं। तर्हि मघवान् इति रूपम् अस्माभिः साधितमेव वर्तते। द्विवचने तावत् मघवन्तौ इति रूपं भवति। तदेव कथयति मघवन्तौ इति सुटि त्रादेशे नुं चे त्रादेशः नुं चेति भावः। त्रादेशः केन मघवा बहुलम्। एवं खलु यद्यपि मघवा बहुलम् इत्यत्र सुटि परतः भवति इति नोक्तं, परन्तु तत् अग्रिमविधानं पठित्वा नाम अग्रे अस्माभिः सुटि नाम शसादितः अग्रे शसादौ वा तत्र श्वयो मघो नाम तद्धिते इति विशिष्टा व्यवस्था काचित् अग्रे पठनीया वर्तते। सद्यः पञ्चरूपाणि प्रथमाविभक्तेः त्रीणि रूपाणि द्वितीयाविभक्तेः च रूपद्वयं तत्र बुद्धौ स्थापनीयम्। त्रादेशः नुं चेति भावः तर्हि मघवन्तौ इति भवति। एवं खलु प्रकृते सर्वनामस्थाने च सम्बुद्धौ इति तु न स्यात्। एवं खलु कथयति शसादौ त्रादेशः इत्युक्तं न तु नुं। सत्यं सत्यं सुटि त्रादेशः नुं चेति भावः। आमां सुटि परतः इदानीं शसादौ इति अग्रे उच्यमानं वर्तते। तत्र त्रादेशः भवति नुं च भवति। आम् परन्तु प्रकृते नाम तत्र उगितिजां सर्वनामस्थाने नैव सर्वनामस्थाने चादहतोः इत्यनेन तत्र दीर्घः न भवति वा इति चेत् न भवति। कुतः? यतोहि नान्तस्य उपधा खलु अपेक्षिता। प्रकृते तु तकारः यः वर्तते तस्य लोपः न भवति। कुतः? तत्र संयोगान्तस्य पद नाम तादृशपदस्य अन्ते विद्यमानत्वाभावात् यस्य अन्ते तत्र संयोगः स्यात्। एवं खलु अत्र औ विभक्तिः परतः भवति, पदत्वस्य बाधः भवति, भत्तुं भवति। एवं खलु अतः तदेव मघवनतौ मघवन्तौ इति एवं किल। अतः प्रकृते उपधा दीर्घः न सम्भवति, अतः मघवन्तौ इति रूपं भवति। सम्यक् बहुवचने तत्र मघवन्तः
इति रूपं जसि परतः। सम्बोधने हे मघवन्, हे मघवन्तौ, हे मघवन्तः। सम्बोधने तदेव उपधः दीर्घः न भवति, असम्बुद्धौ इति वचनत्वात्। ततः द्वितीया विभक्तेः एकवचने मघवन्तं, द्विवचने मघवन्तौ। शसादौ कथयति। आम्, यत्तु मया अधुना उक्तं खलु श्वयुगमघो नाम तद्धिते, तत्तु तृत्वाभावपक्षे अग्रे चर्चयिष्यते। तृत्वपक्षे नास्ति सः विषयः, कः श्वयुगमघो नाम तद्धिते इति। अतः अत्र शसादौ परतः अपि रूपाणि अस्माभिः साधनीयानि वर्तन्ते। समीचीनं। तत्र कथयति शसादौ त्रादेशः, नाम त्रादेशः भवति, न तु नुम्, नाम नुम् तु न भवति। कुतः? असर्वनामस्थानत्वात् इति। यतोहि तत्र उविजां सर्वनामस्थाने अधातोः इत्यत्र सर्वनामस्थाने परतः एव उक्तम्। शसादयः तु सर्वनामस्थानकोटूनान्तर्भवन्ति, तत्र तु पञ्च एव प्रत्ययाः अन्तर्भवन्ति, एवं खलु। मघवतः मूले उक्तं पश्यन्तु। मघवतः नाम द्वितीया विभक्तेः बहुवचनस्य रूपम्। अन्यानि अपि रूपाणि मूले दत्तानि वर्तन्ते। मघवन्तो, मघवन्तः, हे मघवन्, सम्बोधनस्य एकं रूपं दत्तं, तच्च अस्माभिः उच्चारितमेव। द्वितीया विभक्तेः एकवचनं तदेव मघवन्तं, मघवन्तौ, बहुवचनस्य मघवतः इति रूपं दत्तम्। तृतीया विभक्तेः एकवचनस्यापि मूले रूपं दत्तं मघवता, नुं न भविष्यति। द्विवचने मघवद्भ्याम् इति रूपं दत्तं। मघवद्भ्याम् इत्यादि कथयति। कथं? तत्र मघवद्भ्याम् इति भवति खलु। कथयति त्रादेशे, नाम मूलतः तु मघवन् इत्येव शब्दः, तस्य नकारस्य त्रादेशपक्षे, त्रादेशे स्वादिषु इति पदत्वात् जष्ट्वं, नाम स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवति। ततः जष्ट्वम्, एवं खलु। अग्रे कथयति सुपित्रादेशे जष्ट्वे चर्त्वे मघवत्सु, एवं खलु। सुपि परतः आम्, एतद् आदौ एतदुक्तं खलु स्वादिषु इति पदत्वात् जष्ट्वं, तेन मघवद्भ्याम् इति सिद्धम्। अस्तु, विभक्तिशः गच्छामः। बहुवचने भिस् भवति खलु, मघवद्भिः इति भविष्यति। तत्रापि जष्ट्वं, तकारस्य दकारः। व्याख्याता तु यदग्रे कथयन् अस्ति सुपि, सुपि अर्थात् सप्तमी विभक्तेः बहुवचने। अस्तु, अस्माभिः चतुर्थी विभक्तेः रूपं द्रष्टव्यं। चतुर्थ्यां तत्र मघवते, मघवद्भ्यां, मघवद्भ्यः, पञ्चम्यां मघवतः, मघवद्भ्यां, मघवद्भ्यः, षष्ठ्यां मघवतः, मघवतोः, मघवतां, सप्तम्यां मघवति, मघवतोः, मघवत्सु, तदेव कथयति। सुपित्रादेशे जष्ट्वे, नाम सुपि परतः जष्टुम् आदौ भवति। केन? झलाञ्जषोऽन्ते, यतोहि पदस्य अन्ते लभ्यते अयं तकारः, झलवर्णः, स्वादिषु सर्वनामस्थाने इत्यनेन। अतः तस्य स्थाने जष्ट्वेन दकारः भवति, मघवत्सु। तदनन्तरं चर्त्वं, केन? खरिच, खरिपरे झलाञ्चरस्युः। अतः मघवत्सु, मघवत्सु इत्येव तत्र लभ्यते। समीचीनम्। इति इमानि रूपाणि तु मघवा बहुलम् इत्यनेन सूत्रेण यस्मिन् पक्षे मघवन् इति उणादिनिष्पन्नस्य नकारस्य स्थाने तृ इति आदेशः क्रियते, तत्रापि तृ इत्यस्य त् इति अवशिष्यते।
तस्मिन् पक्षे इमानि रूपाणि। यानि तु रूपाणि तावत् तदभावपक्षे वर्तन्ते, तानि अधुना अस्माभिः द्रष्टव्यानि वर्तन्ते। तृत्वाभावे मघवेति, मूले पश्यन्तु, तृत्वाभावे मघवा इति कथयति। कथयति नान्तात् सौराजवद्रूपम् इति भावः। राजा इति कथं साधितं, तद् मघवा, राजन् सु, उपधः दीर्घः, सर्वनामस्थाने च सम्बुद्धौ, एवं खलु। राजान् सु हल्ङ्यादिना सोर्लोपः, न लोपः प्रातिपदिकान्तस्य, क्षन्तव्यः, मघवान् सु सोर्लोपः हल्ङ्यादिना, मघवान्, तदनन्तरं न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः, मघवा इति तत्र सिद्धं भवति। एवं खलु। कथयति अग्रे, अत्र अन्यानि अपि रूपाणि सुटिराजवत् इति वक्ष्यते अग्रे। अर्थात् राजा राजानो राजानः इतिवत् मघवा मघवानौ मघवानः, मघवानं मघवानौ, एतावन्ति रूपाणि, नाम आदितः पञ्चरूपाणि राजन् शब्दवदेव, तानि च वयं जानीमः। अत्र शसि कश्चन विशेषः अग्रे वक्ष्यते, श्वयो मघो नाम तद्धिते, परन्तु ततः पूर्वम् अयं प्रयोगः वेदे अपि भवति लोके अपि भवति इति एतस्य विषयस्य किञ्चित् कथनं कुर्वन् अस्ति ग्रन्थकारः। तत्र कथयति व्याख्याता, पश्यन्तु किं कथयति। ननु इत्यतः पश्यन्तु, ननु मघवा बहुलम् इति सूत्रे अर्वणस्त्रमघोनश्च न शिष्यं छान्दसंहितत् इति वार्तिकभाष्यकैयटेषु, नाम वार्तिके तद्भाष्ये तत्कैयटे च नाम यत्र इदं वार्तिकं पठितं तत्र भाष्यं यद् वर्तते तदादाय च कैयटेन यद्व्याख्यानम् उक्तं वर्तते तत्र, नाम येषु मघवन् शब्दस्य छन्दो मात्र विषयत्वावगमात्, एवं खलु। किमुक्तं तत्र पश्यन्तु, वार्तिकम्, अवर्णस्तु मघोनः, मघोनश्च, अर्वणस्तृ मघोनश्च, न अर्वणः तृ इति आदेशः, मघोनश्च, मघवन् इत्यस्य च तृ इति आदेशः, न शिष्यं न कर्तव्यं, कुतः, छान्दसंहितत्, न तस्य अनुशासनस्य अपेक्षा नास्ति, तत्तु छान्दसं वर्तते इति अभिप्रायः स्यात्। विस्तरेण वार्तिकं द्रष्टव्यं, परन्तु वचनं दृष्ट्वा इदं तु ज्ञायते यत् तद् वैदिकं, वेदे प्रयुज्यते। तर्हि कथयति मघवन् शब्दस्य छन्दोमात्र विषयत्वागमात्, भाष्यादिवाक्यमिदं दृष्ट्वा अयं शब्दः छन्दोमात्र विषयत्वं भजते, नाम वेदे एव प्रयुज्यते। कथं तस्य लोके प्रयोगः, नाम यदि वेदे एव तस्य विषयः स्यात् तर्हि तु भवान् वैदिकप्रक्रियां पृथक्तया रचितवान् अस्ति। तत्रैव अस्य शब्दस्य कथनं व्याख्यानं वा करोति स्म, अत्र कुतः इदं क्रियमाणम् अस्ति इति चेत् तथा नास्ति। इदं वेदे अपि व्यवह्रियते, लोके अपि व्यवह्रियते इत्येतस्मिन् विषये अग्रे उच्यमानं वर्तते। कथयति
छन्दसि छन्दसि वनिपौ इत्यादि मूले पश्यन्तु। छन्दसि वनिपौ च इति इकारः नैव छन्दसि वनिपौ च इति वनिबन्तं मध्योदात्तं छन्दस्येव इति। एवं खलु। कोऽर्थः? कथयति तदस्यास्त्यस्मिन् इति मधुप इत्यधिकारे केशाद्वोऽन्यतरस्याम् इति सूत्रे छन्दसि वनिपौ च इति वार्तिकम्। केशाद्वोऽन्यतरस्याम् इत्यत्र वार्तिकमिदं पठितं वर्तते। छन्दसि ईवनिपौ च वक्तव्यौ वश्च मतुप् च। छन्दसि तदेव वनिप् इति प्रत्ययः भवति इति। तत्र ई इति प्रत्ययोऽपि भवति, परन्तु वनिप् अपि भवति। छन्दसि ईवनिपौ वक्तव्यौ वश्च मतुप् च, नाम वप्रत्ययः मतुप् चापि वक्तव्यः इति। परन्तु ईवनिप् इति प्रत्ययो वनिप् इति प्रत्ययोऽपि उक्तः वर्तते। वन् इति तस्य अवशिष्यते। एवं खलु। कस्मात्? मघशब्दात्। अतएव मघवन् इति सिद्ध्यति खलु। वेदार्थं तद् वर्तते। कथयति अग्रे रथीरभून्मुद्गलानि गविष्टौ सुमङ्गलीरियं वधूः ऋतावानं मघवानमीमहे इति तत्र भाष्यं। नाम भाष्ये एवं रीत्या तत्र मघवानम् इति कृत्वा प्रस्तुतं वर्तते, उदाहरणं प्रदत्तं वर्तते। कथयति तत्र वनिप्रत्ययान्ते मघवन् शब्दे, नाम मघशब्दात् वनिप्रत्ययः यदि क्रियते तस्य वन् अवशिष्यते। मघवन् शब्दे प्रत्ययस्वरेण वकारात् अकारः उदात्तः भवति। मघवन् इत्यत्र वकारात् परतः यः अकारः वर्तते खलु, तस्य उदात्तत्वं भवति। तद् कथं भवति, तस्य विधानं किं, तत्सर्वम् अग्रे पठिष्यते। मघशब्दः फिट् स्वरेण अन्तोदात्तः, नाम यस्मात् वन् प्रत्ययः विहितः तत्र घकारात् परतः यः अकारः सः अन्तोदात्तत्वं भजते फिट् स्वरेण। फिट् स्वराः अपि वर्तन्ते, ते अग्रे पठिष्यन्ते। फिट् सूत्राणि एव सन्ति। कथयति अनुदात्तं पदमेकवर्जम् इति शिष्टस्वरेण मकारात् अकारः मघवत् इत्यत्र मघवन् इत्यत्र प्रथममेव व्यञ्जनं यः मकारः वर्तते, ततः यः अग्रिमः अकारः वर्तते सः कथयति अनुदात्तं पदमेकवर्जमिति शिष्टस्वरेण मकारात् अकारः वकारात् अकारश्च अनुदात्तः इति उच्यते। इदमपि सूत्रम् अग्रे पठिष्यते। कथयति उदात्तादनुदात्तस्य स्वरितः इति वकारात् अकारः स्वरितः। एवं खलु। तथा च मघवन् इति रूपं मध्योदात्तं सम्पद्यते इति। एवं खलु। तदेव च मूले उक्तं। पश्यन्तु, मूले या पङ्क्तिः उक्ता तस्याः व्याख्या तावता पठिता अस्माभिः। किमुक्तं पश्यन्तु। छन्दसि वनिपौ च इति वनिबन्तं मध्योदात्तं छन्दस्येव। तदेव कथयति अग्रे व्याख्याता एतादृशमघवन् शब्दविषयकं छान्दसत्वाभिधानम् खलु। नाम एतादृशमध्योदात्तत्वस्य प्रयोगः छन्दसि भवति, अथवा छान्दसः अयं प्रयोगः वेदे व्यवह्रियते इति भावः। अग्रे कथयति तत्र आदौ मूलपङ्क्तिमेव पश्यन्तु। अन्तोदात्तत्वं तु लोकेऽपि विशेषः, तस्य व्याख्यानम् इतः आरभते व्याख्याता। पश्यन्तु। कन्यन्ते नाम कनिप्रत्ययान्ते यदस्माभिः तत्र उणादिसूत्रेण पठितं। कन्यन्ते तु मघवन् शब्दः वकारात् अकारः प्रत्ययस्वरेण
उदात्तः। नाम मघवन् शब्दे यः वकारः वर्तते तस्मात् परतः यः अकारः वर्तते सः प्रत्ययस्वरेण उदात्तः भवति। तत्प्रत्ययस्वरेण उदात्तत्वविधानम् अनुपदमेव अग्रे ज्ञास्यते। कथयति शिष्टस्वरेण मकारात् अकारः घकारात् अकारश्च अनुदात्तौ, नाम एतौ द्वौ अनुदात्तौ भवतः। तथा च मघवन्निति रूपम् अन्तोदात्तमिति स्थितिः। एवं खलु एतादृशमघवन् शब्दस्तु लोकवेदसाधारणः, नाम अन्तोदात्तत्वयुक्तः मघवन् शब्दः यः अस्ति सः तु लोके अपि श्रूयते, वेदे अपि श्रूयते। तस्य छन्दोमात्रविषयत्वे प्रमाणाभावात्, नाम एतादृश अन्तोदात्तः मघवन् शब्दः यः वर्तते सः वेदे एव प्रयुज्यते इत्यत्र प्रमाणं नास्ति। अतः लोकेपि तादृशस्य प्रयोगः भवितुम् अर्हति। अन्तोदात्तत्वयुक्तः। कथयति अग्रे किञ्च वनोरच इति सूत्रे भाष्यं तत्र एवम् उक्तं किं मघवन् शब्दः अव्युत्पन्नं प्रातिपदिकम् अयमपि मघवन् शब्दः फिट् स्वरेण अन्तोदात्तः लोकवेदसाधारणः एव। भाष्ये किमुक्तं मघवन् शब्दः अव्युत्पन्नं प्रातिपदिकमिति इति उक्तं तत्र। तर्हि अयमपि मघवन् शब्दः नाम अव्युत्पन्नं प्रातिपदिकमिति यस्य कृते उक्तं वर्तते सः अपि मघवन् शब्दः फिट् स्वरेण अन्तोदात्तः भवति, लोकवेदसाधारणः एव। एवं खलु कुतः कथयति छन्दोमात्रविषयत्वे प्रमाणाभावात् इति भावः, नाम वेदे एव एषोऽपि प्रयोक्तव्यः यस्य कृते महाभाष्यकारेण इत्थम् उक्तं किमुक्तं मघवन् शब्दः अव्युत्पन्नं प्रातिपदिकं तद् वेदे एव भवतु इति नास्ति, इत्यत्र प्रमाणं नास्ति। परन्तु एतावदुक्त्वा नाम मूलस्य पङ्क्तेः समन्वयनम् एतावता समाप्तं। मूले किमस्ति अन्तोदात्तत्वं तु लोकेऽपि इति विशेषः। परन्तु ततः परं प्रौढमनोरमाग्रन्थस्य शब्दरत्नव्याख्यानम् एकं प्रसिद्धं, यद्विना प्रौढमनोरमाग्रन्थः न पठ्यते न च अवगम्यते। सः व्याख्याता खण्डयति। तत्र तेन खण्डनमत्र कथयति पश्यन्तु, पठामः शृणुमः एकवारं। कथयति शब्दरत्ने तु न शिष्यं छान्दसंहितत् इति वार्तिकं श्रुतं खलु वदनीय, नाम भाष्ये एवम् उक्तं न शिष्यं छान्दसंहितत् इति उदाहृतभाष्यवार्तिकयोः सामान्यप्रवृत्तयोः मध्योदात्तमात्रविषयसङ्कोचे प्रमाणं न किञ्चिदस्ति। एवं खलु, नाम तत्र मध्योदात्तत्वमात्रस्य विषयसङ्कोचः भवतु, नाम अन्तोदात्तत्वमपि अत्र भवतु, तत् कल्पयित्वा अन्यदपि रूपं लोके व्यवह्रियेत व्यवहरणीयः वा इत्यत्र प्रमाणं किञ्चित् नास्ति। कविप्रयोगाणां तु नाम कविभिः यः प्रयोगः कृतः वर्तते तन्तस्थिवांसं नगरोपकण्ठे इत्यादि विषये बहुशः प्रमाददर्शनात् तेषामपि न आर्षवचनसङ्कोचता। तत्र तस्थिवांसं नाम तस्थिवान् इत्यादयः केचन प्रयोगाः वर्तन्ते, ते प्रयोगाः कविभिः लोकेऽपि प्रयुक्ताः वर्तन्ते, यद्यपि ते वैदिकाः एव भवन्ति। अस्मिन् विषये अपि अग्रे विस्तरेण पठिष्यते। तन्तस्थिवांसं नगरोपकण्ठे इत्यादि विषये बहुशः प्रमाददर्शनात्, नाम एतेषु विषयेषु बहुशः प्रमादः दृश्यते। तेषामपि न आर्षवचनसङ्कोचता, तेषाम् आर्षवचनस्य सङ्कोचता न, आर्षत्वात् कथञ्चित् स्वीकुर्मः। अतः मघवन् शब्दस्य सर्वस्यापि लोके असाधुत्वमेवेति प्रपञ्चितम्। नाम कविभिः अपि यथा तस्थिवांसम् इत्यादयः प्रयोगाः वैदिकप्रयोगाः लोके व्यवहृताः वर्तन्ते, सः तेषां प्रमादः कथञ्चित् आर्षत्वात् वयम् अस्तु कविना प्रयुक्तमिति मन्यामहे, वस्तुतः तथा न भवति।
अतः तदेव तत्र उक्तं मघवन् शब्दस्य सर्वस्य अपि लोके असाधुत्वमेव प्रपञ्चितं। नाम लोके मघवन् शब्दः तु न प्रयुज्यते, लोके सः असाधुरेव इति तत्र प्रपञ्चितं वर्तते। इतोपि विस्तरेण तत्रत्यस्य अभिप्रायस्य ज्ञानाय अस्माभिः प्रौढमनोरमाग्रन्थस्य शब्दरत्नव्याख्यानं तत्र द्रष्टव्यम्। समीचीनम् इत्यस्ति कश्चन विशेषः अत्र। सन्ति अन्येषामपि विचाराः व्याख्यात्रा आनीय अस्माकं कृते उपस्थापितः। मूलम् अत्रत्यं तु स्पष्टम् अस्माकं जातमेव स्यात् इति चिन्तयामि। अयं तु ग्रन्थकारः लोके अपि प्रयोगं वेदे अपि प्रयोगम् उभयथा प्रयोगम् अत्र मघवन् इति शब्दस्य मन्वानः यश्च अस्माभिः पठ्यमानः अवगम्यमानश्च वर्तते। अस्तु, ततः अग्रे कथयति सुटिराजवत् नाम सुट् अर्थात् सुौजसम् औट् एते यदा परतः भवन्ति प्रत्ययाः तदा राजवत् नाम राजन् इति शब्दवत् कथयति। तृत्वा भावपक्षे नान्तत्वात् दीर्घिति भावः इति। नाम तृत्वं यस्मिन् पक्षे न भवति तस्मिन् पक्षे तदेव उदिजां सर्वनामस्थाने नैव सर्वनामस्थाने च असम्बुद्धौ इति एवं खलु। अतः राजन् इत्यस्य रूपाणि साधितानि तद्वत् तत्रापि मघवा मघवानौ मघवानः मघवानं मघवानौ इति भावः सुटिराजवत्। तर्हि सुटि तदेव सम्बोधनमपि यत्र भवति खलु, हे मघवन् हे मघवानौ हे मघवानः एवं रीत्या रूपाणि सन्ति। त्रादेशपक्षे च यानि रूपाणि अस्माभिः साधितानि तेषु अत्र च भवन्तः रूपभेदमपि अथवा रूपव्यत्यासमपि अनुभवन्तः स्युरेव। अग्रे कथयति व्याख्याता शसादावचि मघवन् अस् इत्यादि स्थिते। इत्यादि आदिशब्देन मघवन्टा मघवन्ङे मघवन्ङसि मघवन्ङस् मघवन् आम् मघवन्ङि मघवन् ओस् एते शसादयः शसादिषु अजादयः विभक्तयः याः वर्तन्ते तासु परासु इति भावः। तासु परतः वा इति भावः। तत्र एकम् उदाहृत्य दर्शयति, अन्यत्र अस्माभिः तथैव अवगन्तव्यम्। कथयति सुटिराजवत् नैव शसादौ मघवन् अस् इत्यादि स्थिते अल्लोपो नः इति प्राप्ते मघवन् अस् इत्यवस्थायाम् अल्लोपो नः इत्यनेन मघवन् इत्यत्र इति भस्य अन् इत्यस्य यः अकारः वर्तते तस्य लोपः प्राप्तः, परन्तु सः नेष्टः। लोपः यदि स्यात् तर्हि मघव्नस् मघव्नः सस्य ऋतुविसर्गे सति मघव्नः इति अनिष्टं रूपं, राज्ञः इति वद मघव्नः इति अनिष्टं रूपं स्यात्। एवं खलु। अतः कथयति इति स्थिते अल्लोपो नः इति प्राप्ते श्वयुवमघो नाम सूत्रमग्रे आरभ्यते। अत्र विशेषः कश्चन वर्तते। सूत्रं भवति श्वयुवमघो नाम तद्धिते, क्षन्तव्यः श्वयुवमघो नाम तद्धिते इति। सूत्रस्य पदच्छेदः कर्तव्यः। श्वयुवमघोनाम् इति एकं पदं षष्ठ्यन्तं षष्ठीविभक्तेः बहुवचनान्तं तद्धिते अतद्धिते इति सप्तम्यन्तं। प्रथमस्य पदस्य
विग्रहं व्याख्याता दर्शयन्नस्ति। पश्यन्तु, श्वा च युवा च मघवा च इति द्वन्द्वः। श्वा च युवा च मघवा च, श्वायुवमघवानः तेषां श्वायुवमघोनाम् इति। किञ्च षष्ठ्यां मघोनाम् इत्यपि रूपम् अस्माभिः साधयिष्यते। एतत् सूत्रं पठित्वैव तस्यापि अवगमनम् अर्हति भवितुम्। समीचीनं। ततः प्रकृते किं किम् अनुवर्तते इति। अपि च अतद्धिते इत्यत्रापि विग्रहः अस्ति, इत्यत्रापि समासः अस्ति खलु। न तद्धितः अतद्धितः, तस्मिन् अतद्धिते। सम्यक्। अग्रे कथयति। वसोः सम्प्रसारणम् इत्यतः सम्प्रसारणम् इत्यनुवर्तते। भस्य अधिकृतं, तदेव भस्य इत्यस्य अधिकारे इदं सूत्रं भवति। अल्लोपो नः इत्यतः अनः इति अपकृष्यते इति, तस्य स्वीकारः अत्र भवति। तच्च श्वयुवमघोनां प्रत्येकं विशेषणं, श्वन् युवन् मघवन् एते त्रयः शब्दाः खलु नान्ताः अत्र पठिताः वर्तन्ते। श्वन् शुनकार्थे, युवन् तदेव युवकार्थे, मघवन् इत्यस्य विषये तु वयं पठन्तः स्मः एव। अस्तु, कथयति। प्रत्येकं विशेषणम्, अन् इति त्रयस्यापि विशेषणं भवति, अतः तदन्तविधिः जायते। फलितमाः, अन्नन्तानाम् इत्यादि। तत्र सूत्रार्थं पश्यामः। अन्नन्तानां भसौन्यकानां येषां, केषां, श्वयुवमघोनाम् इति भावः। अन्नन्ताः सन्ति सर्वेपि, अन्नन्ताः सन्ति एव खलु, दृश्यते एव खलु, तथापि अन्नन्तानाम् इति कुतः उच्यते इति अनुपदमेव स्पष्टीभविष्यति। किमुच्यते? अन्नन्तानां भसंज्ञकानां येषाम् अतद्धिते परे, नाम तद्धितसंज्ञकः प्रत्ययः न भवेत् परतः, अतद्धिते परे सम्प्रसारणं स्यात्, एवं खलु। तदेव अल्लोपो नः इत्यनेन अकारस्य लोपः प्राप्यमाणः आसीत्, परन्तु एतेन सम्प्रसारणं तत्र विधीयते। समीचीनम्। आम्, तर्हि ततः अग्रे किम् उच्यते पश्यन्तु। इगणः सम्प्रसारणमिति वकारस्य सम्प्रसारणम् उकारः इति। एतेन सम्प्रसारणं कुतः अनुवृत्तम् इति नोच्यते खलु। वसोः सम्प्रसारणं नैव उक्तं खलु। वसोः सम्प्रसारणम् इत्यतः सम्प्रसारणम् उक्तम्। अस्तु, तर्हि वयं द्वितीया विभक्तेः बहुवचने स्मः। मघवन् शस्, मघवन् अस् इति अस्ति अस्माकं पुरतः स्थितिः। मघवन् अस् इत्यवस्थायामेव तदेव कथयति इग्गणः सम्प्रसारणं, नाम कस्य स्थाने कः वर्णः सम्प्रसारणसंज्ञां प्राप्नोति इति। कथयति वकारस्य सम्प्रसारणम् उकारः। मघवन् प अस्ति खलु, तस्य स्थाने उकारः आगच्छति सम्प्रसारणत्वेन, अतः तत्र उच्यते मघ उ अन् इति स्थितिः जाता। इति स्थिते पूर्वरूपम् उक्तं स्मारयति, नाम पूर्वं सम्प्रसारणाच्च इति अस्माभिः पठितं वर्तते, अतः पूर्वम् उक्तम् एतं विधिं सम्प्रसारणविधिं स्मारयति। सम्प्रसारणाच्च इति मूले पश्यन्तु, सम्प्रसारणाच्च। तर्हि उकारः अकारः च यः वर्तते तयोः पूर्वरूपम् एकादेशः भवति सम्प्रसारणाच्च इत्यनेन, अतः
उभयोः स्थाने उ इत्येव लभ्यते। का स्थितिः जायते? मघ उ न अस् अपि अस्ति, शस् इत्यस्य अस् अपि अस्ति परतः। कथयति इति स्थिते गुणं स्मारयति। आदुगुण इति पूर्वं पठितमस्ति खलु अस्माभिः। आदुगुणः अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुण एकादेशः स्यात्। अतः मघोन अस्, मघोनस् सस्य ऋत्वे विसर्गे सति मघोनः इति प्रयोगः तत्र सिद्धो भवति। समीचीनम्। अत्र अन्यानि अपि रूपाणि तृतीयाविभक्तेः एकवचने मघवा, मघोना, मघवभ्याम् इत्यादीनि रूपाणि अपि अग्रे वक्ष्यन्ते, परन्तु ततः पूर्वं दलप्रयोजनं किञ्चित् उच्यमानं वर्तते। तन्नाम तत्र पदप्रयोजनं, तस्य पदस्य ग्रहणं कुतः इत्यादिकं प्रतिसूत्रं क्रियते खलु यथा प्रायशः तद्वत्। व्याख्याता इङ्गितं करोति अन्नन्तानां किमिति। मूले पश्यन्तु, अन्नन्तानां किं नाम अन्नन्ताः यदा एते भवन्ति तदैव, एवं खलु, नान्यथा। तदेव कथयति। प्रश्नस्य अर्थं बोधयति आदौ व्याख्याता। श्वयुवमघोनाम् अन्नन्तत्व अव्यभिचारात्, नाम एतेषां तु अन्नन्तत्वे कोऽपि व्यभिचारः नास्ति, अन्नन्ताः एव एते भवन्ति वा न? किमर्थम् अन्नन्तत्वविशेषणं? तथापि अन्नन्तत्वविशेषणं कुतः प्रदत्तं? कथयति मघवन् शब्दे नकारस्य त्रादेशपक्षे अपि, नाम मघवन् शब्दः तकारान्तोऽपि सम्पद्यते इति खलु भवता उच्यते। परन्तु त्रादेशपक्षे अपि एकदेशविकृतस्य अनन्यतया, एकदेशविकृतम् अनन्यवत् अन्नन्तत्वसत्त्वात् इति प्रश्नः। नाम एकदेशः विकृतश्चेत् किं छिन्नपुच्छेषु नि सः श्वा एव खलु, गर्दभस्तु न जायते। अस्यापि नकारः तारूपेण विकृतश्चेत् तर्हि सः मघवन्नित्येव खलु, अन्नन्तत्वं तस्य ग्राह्यमेव खलु। अतः पृच्छ्यते किमर्थम् अन्नन्तान् एतान् वक्तुम् अन्नन्तानाम् इति विशेषणं प्रदत्तं सूत्रार्थकरणवेलायां। तदन्तविधिना अयमर्थः यः सम्प्राप्तः सः कुतः इति चेदुच्यते। मघवतः, मघवता, स्त्रियां मघवती। कथयति त्रादेशपक्षे मघवन् शब्दे सम्प्रसारणनिवृत्त्यर्थम् अन्नन्तत्वविशेषणं, नाम त्रादेशः यस्मिन् पक्षे भवति तस्मिन् पक्षे मघवन् शब्दः यः वर्तते तस्मिन् सम्प्रसारणं न भवेत्। नाम त्रान्तस्यापि एकदेशविकृतन्यायं पुरस्कृत्य अन्नन्तत्वम् एव आदाय श्वयुवमघो नाम तद्धिते इत्यनेन सम्प्रसारणं यथा न स्यात्, अन्यथा मघोतः इति किमपि अनिष्टं रूपं भविष्यति तत्र। अतः अन्नन्तत्वविशेषणं नाम अन्नन्तत्वस्य विशेषणं तत्र प्रदत्तम्, एवं खलु। मघवतः, मघवता इत्यादीनि रूपाणि तु त्रादेशपक्षे अस्माभिः साधितान्येव पूर्वं। सम्यक्। अतः इदम् अत्र स्वारस्यं भवति अन्नन्तानाम् इति वचनस्य इति कश्चन विशेषः अत्र भवति। इतः अग्रे एतत् सम्बद्धाः इतोपि सन्ति विशेषाः। तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियमाणः वर्तते। अत्रैव मङ्गलं करिष्यामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 24तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।